विनियोगः अस्य श्री रामरक्षा स्तोत्रमन्त्रस्य बुधकौशिक ऋषिः श्री सीतारामचन्द्रो देवता अनुष्टुप् छन्दः सीताशक्तिः श्रीमान् हनुमान् कीलकम् श्री रामचंद्र प्रीत्यर्थे राम रक्षा स्तोत्र पाठे विनियोगः ध्यानम् ध्यायेदाजानुबाहुम् धृतशरधनुषं बद्धपद्मासनस्थं पीताम्बासोवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलमिलल्लोचनं नीरदाभम् नानालङ्कारदीप्तं दधतमुर्जटा मण्डलं रामचन्द्र स्तोत्र चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसाम् महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामम् रामं राजीवलोचनम् जानकी लक्ष्मणोपेतम् जटामुकुटमण्डितम् शासितोर्धनुर्बाण पाणिं नक्तं चरान्तकम् स्वलीलया जगत्रातु माविर्भूतमजं विभुम् राम रक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदाम् शिरो मे राघवः पातु भालं दशरथात्मजः कौसल्येयो दृशौ पातु विश्वामित्रप्रियः श्रुति घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कंठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्न्यजेत् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटी पातु शक्तिनी हनुमत्प्रभु ऊरु रघुत्तमः पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः पादौ विभीषणः श्रीदः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्रे विजयी विनयी भवेत्
विनये भवेत् पातालभूतलभ्यो पाताले भूतलभ्यो मचारिणश्छद्मचारिणः मचारिणच्छद्मचारिण न द्रष्टुमपि सक्तास्ते न दृष्टमपि सक्तस्ते रक्षितं राम नामभिः रक्षितां राम नामभिः रामेति रामभद्रेति रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर् नरो न लिप्यते पापैः मुक्तिं च विन्दति मुक्तिं च विन्दते जगज्जयित्रैकमन्त्रेण जगज्जयकेत्र मन्त्रेण राम नाम्नाभिरक्षितम् रामे नाम्ना विरक्षितम् यः कण्ठे धारयेत् तस्य या कण्ठे धारयस्ते करस्थाः सर्वसिद्धयः करस्थाः सर्वसिद्धया वज्रपञ्जरनामेदम् वज्रपञ्चनरामेदम् यो रामकवचं स्मरेत् यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र अव्याहताज्ञा सर्वत्र लभते जयमङ्गलम् लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः रामे रक्षामि मां हर तथा लिखितवान् प्रातः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणाम् आरामः कल्पवृक्षाणाम् विरामः सकलप्रदम् विरामः सकलप्रदाम् अभिरामस्त्रिलोकानाम् अभिरामस्त्रिलोकानाम् रामः श्रीमान् सनप्रभुः रामः श्रीमान् सनः प्रभु तरुणौ रूपसम्पन्नौ तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ पुण्डरीकविशालक्षौ क्षीरकृष्णाजिनाम्बरौ क्षीरकृष्णाजिराम्बरौ फलमूलासिनौ दान्तौ फलमूलाशिलौ दान्तौ तापसौ ब्रह्मचारिणौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां श्रेष्ठौ सर्वधनुस्तदाम् रक्षाकुलनिहन्तारौ रक्षाकुलनिरन्तारौ त्रायेतान्नो रघुत्तमौ त्रायेतान्नो रघुत्तमौ आत्तसज्जधनुषा विशुस्पृशा आत्मसाज्यधनुषा विशस्वसा वक्षया सुग्निसङ्गसङ्गिनौ वच्चाशुवाशुनैङ्गनौ रक्षणाय मम रामलक्ष्मण रक्षाय राम राम लक्ष्मण वग्रतः पथि सदैव गच्छताम् वज्रतः पदि सदैव गच्छताम् सन्नद्धः कवची खड्गे सन्नद्धा कवचे खड्गे चापबाणधरो युवा चापबाणधरो युवा गच्छन्मनोरथान्नश्च गच्छान् मनोरथान्नश्च रामः पातु स लक्ष्मणः रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो रामे दाशरथे शूरो लक्ष्मणानुचरो बली लक्ष्मणानुचरो बले काकुत्स्थः पुरुषः पूर्णः काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः वेदान्तवेद्यो यज्ञेयः पुराणपुरुषोत्तमः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् जानकी वल्लभः श्रीमान् प्रमेयपराक्रमः प्रमेय पराक्रमः इत्येतानि जपन्नित्यम् इत्येतानि जपन् नित्यम् मद्भक्तः श्रद्धयान्वितः मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यम् अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः सम्प्राप्नोति न संशयः रामं दूर्वादलश्यामम् रामं दूर्वादलश्यालं पदमाक्षं पीतवाससम् पदमाक्षं पीतवासनं स्तुवन्ति नामभिर्दिव्ये सन्ति न ते संसारिणो नरा ते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं रामं लक्ष्मणं पूर्वज रघुवरं सीतापतिं सुन्दरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं काकुत्स्थं करुणायणं गुणनिधिं
विप्रप्रियं धार्मिकं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं राजेन्द्रं सत्यसन्ध्यं दशरथतनयं दशरथदयनं श्यामलं शान्तमूर्तिं श्यामलं शान्तिमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं राघवं वारणावणिं रामाय रामभद्राय रामाय रामभद्राय रामचन्द्राय वेधसे रामचन्द्राय वेधसे रघुनाथाय नाथाय रघुनाथाय नाथाय सीतायाः पतये नमः सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम रणकर्षक राम राम श्रीराम राम शरणं भव राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वचसा गृह्णामि श्रीरामचन्द्र चरणौ वरसा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये श्रीरामचन्द्र चरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर् सर्वस्व मे रामचन्द्रो दयालु नान्यं जाने नैव जाने न जाने नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा वामे च जनकात्मजा पुरतो मारुतिर्यस्य पुरतो मारुति यस्य वन्दे रघुनन्दनं तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं मनोजवं मामरुतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं वातात्मजं मामरयोर्मुख्यं श्रीरामदूतं शरणं प्रपद्ये श्रीरामदूतं शरणं प्रपद्ये पूजन्तं राम रामेति पूजन्तं राम रामेति मधुरं मधुराक्षरम् मधुरं मधुराक्षरम् आरुह्य कविता शाखाम् आरुह्य कविता शाखं वन्दे वाल्मीकि कोकिलम् वन्दे वाल्मीकि कोकिलम् आपदामपहरतारम् आपदामपहर्तारं दातारं सर्वसम्पदाम् दातारं सर्वसम्पदां लोकाभिरामं श्रीरामम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भूयो भूयो नमाम्यहम् वर्जनं भवबीजान वर्जनं भवबीजानं मर्जनं सुखसम्पदाम् मर्जनं सुखसम्प्रदां तर्जनं यमदूतानां तर्जनं यमदूतानां राम रामेति गर्जनं राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामो राजमणिः सदा विजयते रामं रमेशं भजे रामं रमेशं भजे रामेणाभिहता निशाचरचमु रामेण निर्ता विशाचर शर्मु रामाय तस्मै नमः रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामानास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर भो राम मामुद्धर राम रामेति रामेति राम रामेति
रामेति रमे रामे मनोरमे रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् सहस्रनाम तुल्यं राम नाम वरानने रामे नामे वरानने श्री राम नाम वरानने